या देवी सर्वमङ्गला देव संस्मरणात् पुंसां सर्वतो मङ्गलम् क्लां वरदरं विष्णुं ऋषिवर्णं चतुर्भुजं प्रसन्नवदं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे स्त्रीङ्ग्रयखं स्मरामि यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्भवानी तिरुमतिर्मम हृदये सकलकल्याणभागं यत्र जायते शरणं हरिं सर्वदा सर्वकार्येषु नास्तेषामङ्गलम् येषां हृदयस्थो भगवान् मङ्गलायतन्मर्हीलाभस्तेषां येस्तेषां कुतस्तेषां पराभवः येषामिन्धे वर्ष्यामो हृदयस्थो जनार्दनः आपदां हर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायण नमोऽस्तुते श्रीलक्ष्मीनारायणाभ्यां नमः श्रीउमामहेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः सचेवृन्दराभ्यां इन्द्रादक्षदिक्पालकदेवताभ्यो वन्ददेवशिष्टाभ्यो नमः सीतारामाभ्यो नमः मातापितृभ्यो नमः सर्वेभ्यो महादेवेभ्यो नमः ओम गुरवे सर्वलोकानां विशुद्धे भवरोगिणां विधे सर्वविद्यानां दक्षिणामूर्तये नमः विनायकं गुरुम्बाणं ब्रह्म विष्णुमहेश्वरात् सरस्वतीं प्रणम्यादौ सर्वकार्यार्थसिद्धये अभीप्सितार्थसिद्ध्यर्थं पूजगोदेश्वरैरवे सर्वविघ्नश्चिते तस्मै गणाधिपतये नमः आगमार्थं तदेवानां गमनार्थं च राक्षसान् कुर्यात् घण्टारवं तत्र देवताः स्वाहाञ्जलम् ओम भूदेवब्रह्मरूपेण सर्वेषां हृदयसंस्थितः अतस्त्वां स्थापयामध्ये मदज्ञानमपाकुरु अवक्रान्तभूताद्यः सर्वे ते भुजबालका सर्वेषाम् अविरोधेन ब्रह्मकर्मशमारभेत् ओम पृथ्वी त्रया धृता लोकाः देवी त्वं विष्णुना धृता त्वं च धारय मां देवी।